राम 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 सर्वेभ्यः वेलकम टू लर्निंग टू चैंट श्रीमन नारायणीयम माय स्क्रीन क्लास 70 गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीकांतो मातुलो यस्य जननी सर्वमंगला जनक शंकरो देवः तं वंदे कुंजरानन्दनम् पीतांबरं करविराजित शंखचक्र कौमोदकी सरसिजं करुणा समुद्रं राधा सहायमति सुंदर मंदहासं वातालयेश मनीषं विभावयामि. वी विल स्टार्ट विद द रिविजन. फर्स्ट अर्जुन स्टार्ट ऑफ फ्रॉम 37.1. अर्जुन सांद्रानंद तनो हरे ननु पुरा दैवा सुरे संगरे त्वत्कृत्ता अपि कर्म शेष वशतो ये ते नयाता गतिं तेषां भूतल जन्मनांदिति भुवां भारेण दूरार्दिता भूमिः प्राप विरिंच वाश्रित पदं देवैः पुरैवागतैः. हा हा दुर्जन भूरि भारमथितां पाथो निधौ पातुकां एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे. ऊचे चाम्बुजभूरमूनयिसुराः सत्यन्धरित्र्या वचः नन्वस्या भवताञ्च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वेश्वरपुरस्सरावयमितो गत्वा पयोवारिधिम्. Only have I lost the voice or is everyone able to hear him? Panelist, can you reply? Okay. सर्वे सर्वपुरस्सरावयमितो. अन्ना कैन यू हियर मी? राम राम अन्ना कैन यू हियर मी? ओके. ऊचे चाम्बुजभूरमूनयिसुराः सत्यन्धरित्र्या वचः नन्वस्या भवताञ्च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरस्सरावयमितो. I can hear. Anna, I haven't finished saying shloka. Sure. Yeah. Sorry. Natvatam stumahejavaditi yayuh sakam tava ketanam. Te mugdhanilashali dugdha jaladhes तीरां गतः संगताः यावत्त्वत्पदचिन्तनैकमनसस्त्वावत्सपाथोजभूः त्वद्वाचं हृदये निशम्य शकलानानन्दयन्नूचिवान्
आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम्। नेक्स्ट श्लोक स्फूर्ति। जाने दीन दशामहं दिविशदां भूमेश्च भीमै नृपैः तत्क्षेपाय भवानि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीय वचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीश गतेषु तावक कृपा पीयूष तृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्यां देवकनन्दना मुदवहद्राजा सशूरात्मजः उद्वाहावसितौ तदीय सहजः कंसोऽथ सम्मानयन् एतौ सदया गतः पतिरधे व्योमोत्थया त्वत्किरा अस्यास्त्वामिति मत् सोरि अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात्स तु हन्तु मन्ति गगतां तन्वीं कृपाणीमधात्। गुड्। We'll move on to the new shloka, shloka number 8. Grinhanaha. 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 Chikureshu. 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 Tankhalamatihi. Tankhalamatihi. ताङ्खलमतिः शौरेश्चिरम् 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 सान्त्वनैः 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 नो मुञ्चन् नो मुञ्चन् नो मुञ्चन् पुनरात्मज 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 अर्पणगिरा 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 प्रीतोथ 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 यातो गृहान् यातो गृहान् यातो गृहान् आद्यम् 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 त्वत्सहजम् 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 तथार्पितमपि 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 स्नेहेन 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 नाहन्नसौ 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 दुष्टानामपि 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 देवपुष्टकरुणा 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 दृष्टा हि दृष्टा हि दृष्टा हि धीरे कदा धीरे कदा धीरे कदा गृह्णानश्चिकुरेषु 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 ताङ्खलमतिः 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 शौरेश्चिरं सान्त्वनैः शौरे शौर शौरेश्चिरं सान्त्वनैः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनः
नो मुञ्चन् पुनः नो मुञ्चन् पुनः आत्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यन्त्वत्सहजम् तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देव पुष्टकरुणा दृष्टा हि धीरे कदा गृह्णानश्चिकुरेषु तान् खलमतिशौरेश्चिरं सान्त्वनैः गृह्णानश्चिकुरेषु तान् खलमतिशौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पण गिरा प्रीतोऽथ यातो गृहान् नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथा अर्पितमपि स्नेहेन नाहन्नसौ आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देव पुष्टकरुणा दृष्टा हि धीरे कदा
दृष्टा हि धीरे कदा दुष्टानामपि देव पुष्ट करुणा दृष्टा हि धीरे कदा दुष्टानामपि देव पुष्ट करुणा दृष्टा हि धीरे कदा दुष्टानामपि देव पुष्ट करुणा दृष्टा हि धीरे कदा गृह्णानश्चिकुरेषु तां खलमतिशौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन स्नेहेन नाहन्नसौ दुष्टानामपि देव पुष्ट करुणा दृष्टा हि धीरे कदा गुड नेक्स्ट श्लोक हर्षिता श्लोक नंबर तावत् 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 त्वन्मनसैव द स्लाइड हैजंट चेंज्ड त्वन्मनसैव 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 नारदमुनिः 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 प्रोचे सः प्रोचे सः प्रोचे सः भोजेश्वरम् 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 यूयन्ननु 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 असुरासुराश्च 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 यदवः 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 जानासि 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 किन्न प्रभो किन्न प्रभो किन्न प्रभो मायावी सः मायावी सः मायावी सः हरिर्भवत् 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 वधकृते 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 भावी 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 सुरप्रार्थनात् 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 इत्याकर्ण्य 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 यदून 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 अदूधुनत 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 असौ शौरेश्च असौ शौरेश्च असौ शौरेश्च सूनूनहन् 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 तावत्त्वन्मनसैव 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 नारदमुनिः प्रोचे नारदमुनिः प्रोचे नारदमुनिः प्रोचे सभोजेश्वरम् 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 यूयन्नन् वसुराः यूयन्नन् वसुराः यूयन्नन् वसुराः सुराश्च यदवः सुराश्च यदवः सुराश्च यदवः जानासि किन्न प्रभो जानासि किन्न प्रभो जानासि किन्न
प्रभो मायावी सहरिः मायावी सहरिः मायावी सहरिः भवद्वध कृते भवद्वध कृते भवद्वध कृते भावी सुर प्रार्थनात् भावी सुर प्रार्थनात् भावी सुर प्रार्थनात् इत्याकर्ण्य यदून इत्याकर्ण्य यदून इत्याकर्ण्य यदून अदूधुनदसौ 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 शौरेश्च सूनूनहन् शौरेश्च सूनूनहन् शौरेश्च सूनूनहन् तावत्त्वन्मनसैव नारदमुनिः तावत्त्वन्मनसैव नारदमुनिः तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् प्रोचे स भोजेश्वरम् प्रोचे स भोजेश्वरम् तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयन्नन् वसुराः सुराश्च यदवः यूयन्नन् वसुराः सुराश्च यदवः यूयन्नन् वसुराः सुराश्च यदवः जानासि किन्न प्रभो जानासि किन्न प्रभो जानासि किन्न प्रभो यूयन्नन् वसुराः सुराश्च यदवो जानासि किन्न प्रभो यूयन्नन् वसुराः सुराश्च यदवो जानासि किन्न प्रभो यूयन्नन् वसुराः सुराश्च यदवो जानासि किन्न प्रभो मायावी सहरिर्भवद्वध कृते मायावी सहरिर्भवद्वध कृते मायावी सहरिर्भवद्वध कृते भावी सुर प्रार्थनात् भावी सुर प्रार्थनात् भावी सुर प्रार्थनात् मायावी सहरिर्भवद्वध कृते भावी सुर प्रार्थनात् मायावी सहरिर्भवद्वध कृते भावी सुर प्रार्थनात् मायावी सहरिर्भवद्वध कृते भावी सुर प्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ इत्याकर्ण्य यदूनदूधुनदसौ इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् शौरेश्च सूनूनहन् शौरेश्च सूनूनहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयन्नन् वसुराः सुराश्च यदवो जानासि किन्न प्रभो
मायावी सहरिर्भवद्वधकृते भावी सुर प्रार्थनात् इत्याकर्ण्य यदून दूधुन दसौ शौरेश्च सूनून हन। गुड, वी विल गो टू नेक्स्ट। प्राप्ते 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 सप्तमगर्भताम् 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 अहिपतौ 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 त्वत्प्रेरणात् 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 मायया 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 नीते माधव नीते माधव नीते माधव रोहिणीं त्वम् रोहिणीं त्वम् रोहिणीं त्वम् अपि भोः अपि भोः अपि भोः सच्चित् सुख चित् सच्चित् सुख सच्चित् सुख सच्चित् सुख सच्चित् सुख एकात्मकः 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 देवक्याः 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 जठरं विवेशितः जठरं विवेशितः जठरं विवेशितः विभो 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 संस्तूयमानः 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 सुरैः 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 सत्त्वं कृष्ण सत्त्वं कृष्ण सत्त्वं कृष्ण विधूय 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 रोगपटलीं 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 भक्तिं परां देहि मे भक्तिं परां देहि मे भक्तिं परां देहि मे प्राप्ते सप्तमगर्भताम् प्राप्ते सप्तमगर्भताम् प्राप्ते सप्तमगर्भताम् अहिपतौ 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 त्वत्प्रेरणान्मायया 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 नीते माधव रोहिणीम् नीते माधव रोहिणीं नीते माधव रोहिणीं त्वमपि भोः त्वमपि भोः त्वमपि भोः सच्चित् सुखैकात्मकः सच्चित् सुखैकात्मकः सच्चित् सुखैकात्मकः देवक्या जठरम् देवक्या क्या जठरम् देवक्या जठरम् विवेशिथ विभो विवेशिथ विभो विवेशिथ विभो संस्तूयमानः सुरैः संस्तूयमानः सुरैः संस्तूयमानः सुरैः सत्त्वं कृष्ण विधूय सत्त्वं कृष्ण विधूय सत्त्वं कृष्ण विधूय रोगपटलीं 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 भक्तिं परां देहि मे भक्तिं परां देहि मे भक्तिं परां देहि मे प्राप्ते सप्तमगर्भतामहिपतौ
प्राप्ते सप्तम गर्भतामधिपतौ अहिपतौ प्राप्ते सप्तम गर्भतामहिपतौ प्राप्ते सप्तम गर्भतामहिपतौ त्वत्प्रेरणान्मायया प्राप्ते सप्तम गर्भतामहिपतौ त्वत्प्रेरणान्मायया प्राप्ते सप्तम गर्भतामहिपतौ त्वत्प्रेरणान्मायया प्राप्ते सप्तम गर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधव रोहिणीं त्वम् नीते माधव रोहिणीं त्वम् नीते माधव रोहिणीं त्वम् अपिभो सच्चित् सुखैकात्मकः अपिभो सच्चित् सुखैकात्मकः अपिभो सच्चित् अपिभो सच्चित् अपिभो सच्चित् सुखैकात्मकः अपिभो सच्चित् भो सच्चित् अपि भो सच्चित् सुखैकात्मकः अपि भो सच्चित् सुखैकात्मकः नीते माधव रोहिणीं त्वमपि भो सच्चित् सुखैकात्मकः नीते माधव रोहिणीं त्वमपि भो सच्चित् सुखैकात्मकः नीते माधव रोहिणीं त्वमपि भो सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ देवक्या जठरं विवेशिथ देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः विभो संस्तूयमानः सुरैः विभो संस्तूयमानः सुरैः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः देवक्या जठरं विवेशित विभो संस्तूयमानः सुरैः सत्त्वं कृष्णविधूय सत्त्वं कृष्णविधूय सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे रोगपटलीं भक्तिं परां देहि मे रोगपटलीं भक्तिं पटलीं रोगपटलीं भक्तिं परां देहि मे रोगपटलीं भक्तिं परां देहि मे सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे प्राप्ते सप्तम गर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधव रोहिणीं त्वमपि भो सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये श्रीकृष्णावतारोपक्रमम् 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 नाम सप्तत्रिंशत्तमम्
नाम सप्तत्रिंशत्तमम् नाम सप्तत्रिंशत्तमम् रिपीट नाम सप्तत्रिंशत्तमम् नाम सप्तत्रिंशत्तमम् नाम सप्तत्रिंशत्तमम् दशकम् समाप्तम् दशकम् समाप्तम् दशकम् समाप्तम् इतिश टेल द होल थिंग इति श्रीमन्नारायणीये श्रीकृष्णावतारोपक्रमं नाम सप्तत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नेक्स्ट् ओवर् स्पूर्ति 37th दशक वि कंटिन्यू वित् कृष्णावतार 38 सॉरी 38 ashtatrimshattama vasanta tilaka we have seen this meter multiple times no problem with it ananda roopa twice okay sorry ananda roopa ananda roopa Yeah. Can you hear Hagavannayi. me? Hagavannayi. Hagavannayi. Devatare. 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 Prapte Pradipta. Prapte Pradipta. प्राप्ते प्रदीप्त भवदंग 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 निरीयमाणैः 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 कांतिव्रजैः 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 इव घनाघन इव घनाघन इव घनाघन मण्डलैर्द्याम् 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 आवृण्वति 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 विरुरुचे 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 किल वर्षवेला किल वर्षवेला किल वर्षवेला आनन्दरूप भगवन् आनन्दरूप भगवन् आनन्दरूप भगवन् अयितेवतारे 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 आनंद रूप भगवन् नयितेवतारे आनंद रूप भगवन् नयितेवतारे आनंद रूप भगवन् नयितेवतारे प्राप्ते प्रदीप्त प्राप्ते प्रदीप्त प्राप्ते प्रदीप्त भवदंग निरीयमाणैः भवदंग निरीयमाणैः भवदंग निरीयमाणैः प्राप्ते प्रदीप्त भवदंग निरीयमाणैः प्राप्ते प्रदीप्त भवदंग निरीयमाणैः प्राप्ते प्रदीप्त भवदंग निरीयमाणैः कांतिव्रजैरिव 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 घनाघनमण्डलैर्द्याम् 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 कान्तिव्रजैरिव घनाघनमण्डलैर्द्याम्
कांति व्रजैरिव घना घना मंडलैभ्याम कांति व्रजैरिव घना घना मंडलैभ्याम आवृण्वती विरुरुचे आवृण्वती विरुरुचे आवृण्वती विरुरुचे किल वर्षवेला किल वर्षवेला किल वर्षवेला आवृण्वती विरुरुचे किल वर्षवेला आवृण्वती विरुरुचे किल वर्षवेला आवृण्वती विरुरुचे किल वर्षवेला आनंद रूप भगवन्नयि देवतारे प्राप्ते प्रदीप्त भवदंग निरीयमाणैः कांति व्रजैरिव घना घन मंडलैभ्याम आवृण्वती विरुरुचे किल वर्षवेला once more आनंद रूप भव आनंद रूप भगवन्नयि देवतारे प्राप्ते प्रदीप्त भवदंग निरीयमाणैः कांति व्रजैरिव घना घन मंडलैभ्याम आवृण्वती विरुरुचे किल वर्षवेला गुड नेक्स्ट अर्जुन आनंद सेकंड श्लोक आशासु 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 शीतलतरासु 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 पयोदतो यैः पयोदतो यैः पयोदतो यैः आशासित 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 आप्तिविवशेषु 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 च सज्जनेषु च सज्जनेषु च सज्जनेषु नैषाकरोत् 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 अयविधौ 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 निशिमध्यमायां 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 क्लेशापहः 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 त्रिजगतां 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 त्वमिहावीरासीः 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 थर्ड लाइन इज स्पिटेड रॉन्गली इट इज नैषाकर उदयविधो नॉट करोत उदयविधो इट इज नैषाकर उदयविधो राइजिंग ऑफ द मून आशासु शीतलतरासु आशासु शीतलतरासु आशासु शीतलतरासु पयोदतो यैः पयोदतो यैः पयोदतो यैः आशासु शीतलतरासु पयोदतो यैः आशासु शीतलतरासु पयोदतो यैः आशासु शीतलतरासु पयोदतो यैः आशासि तप्तिविवशेषु आशासि तप्तिविवशेषु आशासि तप्तिविवशेषु च सज्जनेषु च सज्जनेषु च सज्जनेषु आशासि
तप्ति विवशेषु स च आशासि तप्ति विवशेषु च सज्जनेषु आशासि तप्ति विवशे सॉरी आशासि तप्ति विवशेषु स सॉरी आशासि तप्ति विवशेषु च सज्जनेषु आशासि तप्ति विवशेषु च सज्जनेषु नैषाकरोदयविधौ निशिमध्यमायां नैषाकरोदयविधौ निशिमध्यमायां नैषाकरोदयविधौ निशिमध्यमायां नैषाकरोदयविधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीहि क्लेशापहस्त्रिजगतां त्वमिहाविरासीहि क्लेशापहस्त्रिजगतां त्वमिहाविरासीहि क्लेशापहस्त्रिजगतां त्वमिहाविरासीहि आशासितप्तिविवशेषु च सज्जनेषु नैषाकरोदयविधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीहि आशासु शीतलतरासुपयोदतो यैः आशासि तप्तिविवशेषु च सज्जनेषु नैषाकरोदयविधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीः Or else we will finish it here. We have only 7 minutes to go. We will take this next time. We will take this. This is fine. It's okay. Ram, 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 Sarvebhya. If you have any questions, just type it down. We shall continue next time. And, any questions, just type it and show it. Or else, we'll finish the class here. And Ram, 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 Sarvebhyah. You have Balya special. That's okay. We will take this next class, I think. We will take next class. Balya Sprishapi will start next class. Maybe I'll just... I will tell these shlokas, just put it from the 37th dashakam. I will repeat the whole, hopefully the my charge works. Start it from 37 degree. Yes, done. Atha saptatrimshattaman dashakam. सान्द्रानन्दतनो हरेन नुपुरा दैवासुरे सङ्गरे त्वत्कृत्ता अपि कर्म शेषवशतो ये तेन याता गतिम् तेषां भूतलजन्मनान्दिति भुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरि भारमथितां पाथो निधूपातुकां
एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता मही देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चम्बुजभूनमुनयि सुरा सत्यं धरित्र्या वचः नन्वस्या भवतां च रक्षण विधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरावयमितो गत्वा पयो वारिधिं नत्वा तं स्तुमहे जवादितीययुस्साकं तवाकेतनम् ते मुग्धा निलशालिदुग्धजलधे स्थिरङ्गता सङ्गताः यावत्त्वत्पदचिन्तनैकमनसस्तावत्सपाथो जभूः त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम् जाने दीनदशामहन्दि विशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीय वचनं पाथो जभूरूचिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापितः स्वां तेष्वेष गतेषु तावक कृपा पीयूष तृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्य पुण्योत्तरे धन्यां देवकनन्दना मुदभद्राजा सशूरात्मजः उद्वाहावसितौ तदीय सहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतोऽहन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्वीं कृपाणीमधात् गृह्णानश्चिकुरेषु तां खलमतिशौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरत्नजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयन्नन्वसुरासुराश्च यदवो जानासि किन्नः प्रभो मायावी सहरिर्भवद्वध कृते भावीसुरप्रार्थनात् इत्याकर्ण्यचेदूनदूधुनदसौ शौरेश्च सूनूनहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे इति श्रीमन्नारायणीये कृष्णावतारोपक्रमं नाम सप्तत्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते ऐ विल् टेल् द नेक्स्ट् त्री श्लोकास् ऐ एम् गेट् डिस्कनेक्टेड् देन् यू केन् स्विच् आफ् द मीटिङ्ग्स् पूर्ति आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्त भवदङ्गनिरीयमाणैः कान्तिप्रजैरिव घनाघनमण्डलैर्द्या आवृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतो यैः आशासिताप्तविवशेषु च सज्जनेषु
नैषाकरोदय विधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीः। राम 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 सर्वेभ्यः, शुभमस्तु, शुभरात्रिः, अग्रिमसप्ताहान्ते द्रक्ष्यामः।